नमो नमः श्रीमात्रे नमः। ओम खं ब्रह्मा। अद्य वयं भासनाटकस्य षष्ठभागस्य विषये आलोचनां करिष्यामः। एतस्य नाटकस्य षष्ठभागस्य विषयस्य नाम भवति प्रतिमानाटकं भासः। तर्हि अयान्तु विषयारम्भं कुर्मः। प्रतिमानाटकम् एकं दृश्यकाव्यम् अथवा नाटकं भवति। प्रतिमानाटकस्य रचयिता भासः अस्ति। प्रतिमानाटके रामवनगमन कथा संक्षेपेण वर्णिता अस्ति। प्रतिमानाटके 7 अंकाः सन्ति। प्रतिमानाटकं रामायणात् आगतम् अस्ति। प्रतिमानाटके श्रीरामः नायकः भवति। प्रतिमानाटके देवी सीता नायिका अस्ति। प्रतिमानाटके दशरथस्य प्रतिमायाः वर्णना कृता अस्ति। प्रतिमानाटके भरतः मुख्यपात्रविशेषः अस्ति। प्रतिमानाटके अंगीरसः अथवा करुणरसः प्रधानरसः भवति। प्रतिमानाटके मुख्या रीति पांचाली रीति अस्ति। प्रतिमानाटके मुख्य गुणाः माधुर्य गुणाः वर्तते। प्रतिमानाटके प्रधाना वृत्तिः भारतीय वृत्तिः विद्यते। प्रतिमानाटकस्य मूलस्रोतः रामायणात् आगतं वर्तते। अद्य एतावत् पर्यन्तं षष्ठभागस्य विषये वयम् आलोचनां कृतवन्तः। श्वः सप्तमभागस्य विषये आलोचनां करिष्यामः। अतः सर्वेभ्यः धन्यवादाः। नमो नमः।